विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा नेत्रया यत्साक्षात्कुरुते कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरमूर्तये नम इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञैर्विकल्पं पुनः मायाकल्पितदेशकालकलन वैचित्रिचित्रीकृतं मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्दकं भासते साक्षात् वेदवचसा यो बोधयत्याश्रितान् यत्साक्षात्करुणा भवे पुनरा तस्मै श्रीगुरमूर्तये न म इदं श्रीदक्षिणामूर्तये नानाचित्रघटोदरस्थितमहादीपप्रभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिः स्पन्दते तमेव तस्मै श्रीगुरमूर्तये नम इदं श्रीदक्षिणामूर्तये देहं प्राणम् अपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीभालान्द जडोपमस्त्वहमिति भ्रान्त्या भ्रुसंवादिनः मायाशक्तिविलासकल्पितमः व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशो मायासमच्छदनात् सन्मात्रः करणोपसंहरणतो यो भूषिशुपुमान् प्राग्रस्वप्नमिति प्रबोधसमये यः प्रत्यभिजायते तस्मै श्रीगुरमूर्तये नम इदं श्रीदक्षिणामूर्तये बाल्याद्विष्यपि जाग्रदादिषु तथा सर्वस्वस्थास्वपि व्यावृत्तस्वनुवर्तमान अहमित्यन्तस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुत्रय भद्रय तस्मै श्रीगुरमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तदेव पितृपुत्राद्यात्मना भेदतः स्वप्ने जाग्रतिवाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरमूर्तये नम इदम् श्री, श्री दक्षिणामूर्तये भूरम्भांसनलो निलोम्बरमहर्नाथो हिमां सुप्मान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्याष्टकम् नान्यत् किञ्चन विद्यते विमृश्रतं यस्मात् परस्मत् तस्मै श्रीगुरुमूर्तये न इदं श्री, श्री दक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेना च श्रवणात् तदा दमननात् ध्यानात् च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्धे तत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्